ఇక్కడ ఇది ఒక్కడ పవర్ తీసుకో ఇక్కడ మధ్యలో నిలబడతారు మళ్ళీ అందరూ వచ్చి దానివల్ల నిలబడతారు మధ్యలో అందరూ. విగ్రహం వాళ్ళదేనా? నయం చాలా చీప్. ఈ అబ్బాయి ఈయన తప్పు వేసుకుంటాడు మంచిగా రామారెడ్డి మన విగ్రహాలు అవన్నీ పెట్టి అయితే మనం బయట తెప్పించుకుంటాం. సీజన్ ఒకసారి 10 సీతారాం గ్రసం కళ్యాణ్ మీకు 21 ఇచ్చిన బాగా సెట్లు ఉన్నాయి విగ్రహాలైన దగ్గర. విగ్రహాలు ఇట్లా పూలు ఉంటుంది ఏంటి? సిట్టింగ్ అన్న మంచిగా అది ఇట్లా మనకి ఉంటాయి కదా सीता महालक्ष्मी माता की जय। अस श्री श्री राम तारक षडाक्षरी महामंत्रस्य श्री लक्ष्मणो महामंत्रस्य अगस्त्य ऋषिः श्री लक्ष्मण महामंत्रस्य अगस्त्य गायत्री श्री लक्ष्मणो देवता लं बीजं नमः शक्तिः लक्ष्मणायति कीलकं लक्ष्मण देवताध्यर्थे जपे विनियोगः लामङ्गुष्ठाभ्यां नमः लीं तर्जनीभ्यां नमः लो मध्यमाभ्यां नमः लैमनामिकाभ्यां नमः लौं कनिष्ठिकाभ्यां नमः लः करतलकनिष्ठाभ्यां नमः लामृतयाय नमः लीं शरसे स्वाहा लोशिकायडो लैङ्कवचायुं लौत्रयशोडो लहस्त्राय पटो भूर्वस्वमे दिग्बन्धः ध्यानं द्विभुजं स्वर्णरुचिरतनं पद्मनिभेक्षणं तनुर्बाणधरं राम सेवा संसक्तमानसं सर्वलक्षणसम्पन्नं ध्याये लक्ष्मणमन्वहम् इति ध्यात्वा लं पृथ्वी तत्त्वात्मने गन्धं परिकल्पयामि अमाख्य तत्त्वात्मने पुष्पं परिकल्पयामि यं वायु तत्त्वात्मने धूपं परिकल्पयामि प्रथमं ते सत्त्वात्मने दीपं परिकल्पयामि अमृतत्वात्मने अमृतोपहारं परिकल्पयामि सर्वतत्त्वात्मने सर्वोपचारं परिकल्पयामि ॐ ह्रीं क्लीं लं लक्ष्मणाय नमः इति मन्त्रं जपेत्। शिवसाई
लक्ष्मण भगवान की जय। अस्य श्री रामचंद्र श्री महामंत्रोत्तरांग श्री भरत महामंत्रस्य अगस्त ऋषि गायत्री छंदः श्री भरतो देवता बम बीजम नमः शक्तिः प्रदायेति कीलकम श्री भरत देवता प्रदायते च मे विनियोगः वामंगुष्ठाभ्यां नमः विवर्धनेभ्यां नमः भूमध्यमाभ्यां नमः वैमनामिकाभ्यां नमः वंकनिष्ठिकाभ्यां नमः महा कर्णपुष्टाभ्यां नमः वामहृदयाय नमः भीमशिरसे स्वाहा भूषिकायडो वयं कवचायुं भौ नित्रयोषडो भास्त्रायपडो भूर्भस्वमेति बन्धः ध्यानं विभुजनं श्यामलं शान्तं रामसेवापरायणं भरतं कामदातारं कैकेयी तनजं भजे नमृतत्वात्मने बंभरदाय नमः। गन्धं परिकल्पयामि पुष्पं परिकल्पयामि धूपं परिकल्पयामि दीपं परिकल्पयामि अमृतोपहारं परिकल्पयामि सर्वोपचारान् परिकल्पयामि। ओम ह्रीं क्लीं बंभरदाय नमः इति मन्त्रं 10 वारं जपेतु। वस्त श्री रामचंद्र श्री महामंत्रोत्तरा शत्रुघ्न महामंत्रस्य अगसृजिः गायत्री छन्दः शत्रुघ्नो देवता शं बीजं नमः शक्तिः शत्रुघ्नायेति कीलकं मम श्री शत्रुघ्नदेवताध्यर्थे जपे विनियोगः सामङ्गुष्ठाभ्यां नमः श्रीं दर्जनेभ्यां नमः सुमध्यमाभ्यां नमः शवनामिकाभ्यां नमः सौकनिष्ठिकाभ्यां नमः सह करतनकविष्टाभ्यां नमः सामृतयाय नमः श्रीं शिरसे स्वाहा श्रीं शिखजडो श्रीं कवचायुं सौ नेत्रावषडो सहस्राय पटो भूर्भस्वमे दिग्बन्धः ध्यानं द्विभुजं स्वर्णरुचिरतनं रामसेवापरायणं सुमित्रातनयं देवं शत्रुघ्नं कलये सदा लम्बृतत्वात्मने अमृतोपहारं परिकल्पयामि सर्वोपचारान् परिकल्पयामि। ओम ह्रीं क्लीं शं शत्रुघ्नाय नमः इति मन्त्रं जपेतु। शत्रुघ्न भगवान की जय। अस्य श्री राम तारक श्री महामंत्रोत्तरांग श्रीमदांजनेय महामंत्रस्य रामचंद्रो भगवान ऋषिः अनुष्टुप् छन्दः श्रीमदांजनेयो देवता मारुतात्मजेति वेदो अंजना सोनिति शक्तिः वायुपुत्रेति कीलकं श्रीमदांजनेय प्रसादित्यर्थे जपे विनियोगः आंजनेयाय नमः अंगुष्ठाभ्यां नमः हृदयाय नमः रुद्रमूर्तये नमः तर्जनेभ्यां नमः शिरसे स्वाहा वायुपुत्राय मध्यमाभ्यां नमः शिखायडो रामदूताय अनामिकाभ्यां नमः कवचायुं अग्निगर्भाय कनिष्ठिकाभ्यां नमः नेत्रे वषडो ब्रह्मास्त्रनिवारणाय कर्णपुष्टाभ्यां नमः अस्त्राय पडो भूर्भस्वमे दिग्बन्धः ध्यानं ध्यायेत् बालदिवाकरद्युतिनिमं देवारिदर्पापहम् देवेन्द्रभोगं प्रशंसेशं देदेप्यमानं रुचा सुग्रीवाय समस्तमारुतं सुव्यक्ततत्त्वं प्रियं संसक्ताकरलोचनं भवनिजं पीताम्बरालङ्कृतम् इति ध्यात्वा लम्बृतत्वात्मने गन्धं परिकल्पयामि पुष्पं परिकल्पयामि धूपं परिकल्पयामि दीपं परिकल्पयामि अमृतोपहारं परिकल्पयामि सर्वोपचारान् परिकल्पयामि। ओम नमो भगवते वायुनन्दनाय नमः इति मन्त्रं जपेतु। आंजनेय भगवान की जय। दशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। राम गायत्रीं यथाशक्तिं जपित्वा ओम नमो भगवते रघुनन्दनाय अक्षोक्षदाय मदरप्रसन्नवदनाय वरदेशबलाय रामाय विष्णवे नमः इति मूलमन्त्रं यथाशक्तिं जपित्वा सर्वं श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत् समेत नमस्ते गुह्याद् गुह्यगोप्तीर्थं पुराणास्मकृतं जपं सिद्धिर्भवति मे देदा तत्त्वदान् रघोत्तमा मन्त्रोच्चारणपूर्वकं कृतं जपं भगवते श्री राजेन्द्रार्पणमस्ति दक्षिणास्ते समर्पयेतु। राजा रामचंद्र भगवान की जय। सीतारामचंद्र भगवान की जय।
పవన సుత వీర హనుమాన్ కీ జై. అవధూత చింతన శ్రీ గురుదేవ దత్త. కన్నుల పండుగగా రామ వసంత నవరాత్రోత్సవాలు అత్యంత వైభవోపేతంగా మన రామ మందిరం నందు నిర్వహించడం జరుగుతుంది. ప్రాతకాల మూలమంత్ర అనుష్ఠానాన్ని పూర్తి చేసుకొని రామ దశావరణ మహాపూజనము అత్యంత సాంబ